ನಿಮಗೆ ಕೊಡ್ತೀನಿ. के न सन्ति सर्वे सन्ति राखी कः नास्ति संग्राम बक्वा आगतः न्यक्कारो ह्ययमेव मे यदरयस्तत्राप्यसौ तापसः सोऽप्यत्रैव निहन्ति राक्षसकुलं जीवत्यहो रावणः धिक् धिक् शक्रजितं प्रबोधितवता किं कुम्भकर्णेन वा स्वर्गग्रामटिका विलुण्ठनवृथोच्छूनैः किमेतद्भुजैः। अस्य अर्थः यः अस्माभिरवलोकितः। चिन्तामग्नस्य रावणस्य इदं वचनम्। मम शत्रवः सन्ति इत्येव मां प्रतिधिक्कार तत्रापि असौ दुर्बल देहवान् तापसः सः पुनः अस्माकं स्थानमागत्य एव राक्षसकुलं निहन्ति। तस्मिन् काले पुनः रावणः जीवति इत्यादिकं चिन्तया किमपि अयं विलपन्नस्ति। किं वदति ग्रन्थकारः अस्य श्लोकस्य विधेयाविमर्शदोष दुष्टतया काव्यत्वं न स्यात्। प्रकरणं किम् अस्ति? चतुर्वर्ग फलप्राप्तिसाधनभूतं काव्यम्। तस्मात् महत् किञ्चिदस्ति लोके। अत एव अस्य लक्षणादिकं मया अस्मिन् ग्रन्थे निरूप्यते इति ग्रन्थकारः पूर्वं प्रतिज्ञातवान्। तदा किमापतति? किं नाम काव्यं? काव्यलक्षणं किम् इति प्रश्नः उदेति। काव्यलक्षणं किमिति प्रश्ने सति प्राचीनः कश्चिदाह काव्यलक्षणं कथितवान् कश्चन। सः उक्तवान् तददोषौ शब्दार्थौ सगुणावदलङ्कृति गुणः क्वापि इति काव्यलक्षणम् उक्तवान्। तत्र शब्दार्थौ काव्यम्, शब्दार्थौ काव्यमिति स्थितं। कीदृशौ शब्दार्थौ इति चेत् अदोषौ दोषरहितौ
दोषरहितौ शब्दार्थौ पुनः सगुणौ गुणयुक्तौ माधुर्यम् ओजः प्रसादः इति ये त्रयो गुणाः विद्यन्ते तेषु यत्किञ्चित् गुणान्वितौ शब्दार्थौ पुनः कदाचित् क्वापि इत्यस्य तात्पर्यं कदाचित् सति सम्भवे अनलङ्कृति अलङ्कारशून्यम् अपि अलङ्कारयुक्तौ स्यातामेव कदाचित् न चेदपि स्वीक्रियते इत्यर्थः। ईदृशौ शब्दार्थौ काव्यम्। कश्चन सामान्यः जनः ईदृशं लक्षणम् उक्तवान् चेत् अस्मिन् ग्रन्थे तस्य गणना न स्यात् कदाचित्। कश्चन महान् जनः इति प्रसिद्धः उक्तवान् इति हेतोः तस्य वाक्यस्य परामर्शः अत्र क्रियमाणः अस्ति। इदानीं शब्दार्थौ काव्यम् इति तु युज्यते इत्यर्थः। तत्र अस्माकं सम्प्रति विप्रतिपत्तिः नास्ति, कलहः अस्माभिः अत्र न क्रियते, किन्तु अदोषौ काव्यौ इति तु संशयास्पदं स्थानमस्ति चिन्तकानां कृते। यतोहि न्यक्कारो ह्ययमेव मे इत्यादिः अयं यः श्लोकः अस्ति, अथवा ईदृशाः अन्ये अन्ये बहवः श्लोकाः लभ्यन्ते। तेषु श्लोकेषु दोषः विद्यते। अस्मिन् श्लोके कः दोषः अस्ति? विधेयाविमर्शदोषः। विधेयम् इति शब्दस्य कः अर्थः? वाक्ये प्रतिपाद्यतया प्रधानः अर्थः विधेयः। वाक्ये प्रतिपाद्यतया प्रधानः अर्थः विधेयः। भवद्भिः व्याकरणशास्त्रे न्यायशास्त्रे अग्रे तत् पठिष्यते। उद्देश्यं विधेय इति। वाक्ये भागद्वयं भवति। विधेयभागः नाम वाक्ये प्रतिपाद्यतया प्रधानः अर्थः, प्रतिपाद्यतया मुख्यः विधेयः। विधेयः अर्थः भवति। विधेयाविमर्शदोषः नाम वाक्ये प्रतिपाद्यतया प्रधानस्य अर्थस्य अप्रधानतया प्रतिपादनम्। वाक्ये यः प्रतिपाद्यः अर्थः अस्ति, वाक्ये यः प्रधानतया प्रतिपाद्यः अस्ति, तस्य अप्रधानतया प्रतिपादनं विधेय अविमर्शदोषः। विधेयः मुख्यः यः अर्थः अस्ति, वाक्ये वक्तव्यः मुख्यः अर्थः, तस्य अविमर्शः, अनालोचनम्, अविचारः शब्दप्रयोक्त्रा कृतः इत्यर्थः। विधेयाविमर्शदोषः। वाक्ये प्रतिपाद्यस्य अर्थस्य अप्रधानतया प्रतिपादनं विधेयाविमर्शदोषः। अन्यथा किमपि क्रियते। पुस्तकं कुत्र अस्ति इति प्रश्ने कृते सति सुन्दरं पुस्तकम् उत्पीठिकायाम् अस्ति, एवं किमपि वदति। प्रधानतया यद् वक्तव्यं तत् विहाय अन्यत् किमपि वदति। विधेयस्य वाक्ये प्रतिपाद्यतया प्रधानस्य अर्थस्य अविमर्शः, अविचारः। विचारः शब्दप्रयोक्त्रा सम्यक् न क्रियते चेत् तथा भवति। अयं दोषः यः अस्ति, अयं दोषः वाक्यप्रयोगे असकृदस्माभिः क्रियते। पुनः दोषस्य सम्यक् चिन्तनं भवति सप्तमपरिच्छेदे, अत्रैव साहित्यदर्पणग्रन्थे दोषनिरूपणपरिच्छेदः एव अस्ति। अयं सप्तमपरिच्छेदः तत्र अस्ति।
विधेयाविमर्शदोषः इति उच्यते। अस्मिन् श्लोके सः दोषः अस्ति। विधेयाविमर्शदोषः कुत्र अस्ति? ग्रन्थकर्तारः निक्कारो ह्ययमेव मे यत् अरयः इत्यत्र दर्शयन्ति तत् त्यजामः वयं, तत् न भवति। स्वर्गग्रामटिका विलुण्ठनवृथोच्छूनैः किमेभिर्भुजैः इत्यत्र अस्ति। स्वर्गग्रामटिका विलुण्ठनवृथोच्छूनैः किमेभिर्भुजैः। स्वर्गग्रामटिका विलुण्ठन एवं स्वीक्रियते। रावणः एवं चिन्तयन्नस्ति, स्वर्गग्रामटिका विलुण्ठनवृथोच्छूनैः किमेभिर्भुजैः। कवेः विवक्षा इत्थमस्ति। रावणः पूर्वकाले स्वर्गरूपकुग्रामस्य विलुण्ठनं कृतवान्। तत्र तस्य बाहवः शौर्यं प्रदर्शितवन्तः। उच्छूनाः, उच्छूनः नाम शौर्यं प्रदर्शितवन्तः बाहवः, शक्तिशालिनः, शक्तिमन्तः बाहवः। ते बाहवः, तादृशाः बाहवः स्वर्गग्रामटिकायाः लुण्ठने उच्छूनाः। किन्तु अस्मिन् प्रसंगे रामसेनया साकं युद्धं कर्तव्यमिति यः प्रसङ्गः उत्पन्नः अस्ति, तस्मिन् समये काले ते बाहवः वृथा जाताः, व्यर्थाः जाताः। पूर्वकाले तादृशं महत् कार्यं कृतवन्तः मे बाहवः भुजाः सम्प्रति वृथाः। एवं कवेः विवक्षा अस्ति। किन्तु वाक्यनिर्माणे कविः किं कृतवान्? समासे मुख्यम् अर्थं गुणीकृतवान्, अप्रधानतया निरूपितवान्। पश्यन्तु अत्र स्वर्गग्रामटिका विलुण्ठनवृथोच्छूनैः किमेभिर्भुजैः इत्यस्ति। समासः कथं सम्भवति? स्वर्गग्रामटिका विलुण्ठने वृथा उच्छूनैः, तथा सम्भवति खलु समासे। एवं न भवेत्। स्वर्गग्रामस्य लुण्ठनं तेन यत् पूर्वकाले कृतमस्ति तत् सार्थकमेव आसीत्, वृथा लुण्ठनमिति न। सम्प्रति वृथायमानाः बाहवः, सम्प्रति वृथायमानाः बाहवः, पूर्वं न वृथायमानाः। एतत् इंटरप्रिटेशन क्रियते चेत् किं भवति? विलुण्ठनकाले, स्वर्गग्रामटिका लुण्ठनकाले एव वृथा उच्छूनाः, वृथा शौर्यं प्रदर्शितवन्तः इति भवति। स्वर्गग्रामटिका लुण्ठनकाले शौर्यप्रदर्शनम् आवश्यकमासीत्, वृथा न तद्। किन्तु कवेः समस्तपदविन्यासे किञ्चित् स्खलनमुत्पन्नम्। तेन किं जातं? सम्प्रति वृथायमानाः बाहवः इति यः विवक्षितः प्रतिपाद्यः मुख्यः अर्थः स्यादत्र, सः अर्थः गुणीभूतः। विधेयस्य अंशस्य अपरामर्शः, अविचारः, अविमर्शः, विधेयाविमर्शः। बहु स्पष्टमस्ति खलु? स्वर्गग्रामटिकायाः विलुण्ठने वृथा उच्छूनैः मम एभिः भुजैः किम् इति रावणः प्रश्नं करोति कवेः वाक्ये।
वस्तुतः का विवक्षा अस्ति? स्वर्गग्रामटिकायाः लुण्ठने उच्छूनैः, किन्तु अधुना वृथा जातैः भुजैः एवं भवेत्। किन्तु समासे तथा अन्वयः कर्तुं न शक्यः। शब्दः मध्ये प्रविष्टः अस्ति खलु, वृथा शब्दः, एवमेव अन्वयः कर्तव्यः। तदा किं भवति? स्वर्गग्रामटिकायाः विलुण्ठने व्यर्थतया एव शौर्यं प्रदर्शितवद्भिः मम एभिः बाहुभिः किमिदानीम् इति भवति। अयमर्थः अनिष्टः अस्ति अस्माकं। स्वर्गग्रामटिका विलुण्ठनकाले वृथा उच्छूनाः बाहवः इति नास्ति। आवश्यकता अस्ति इति कारणादेव उच्छूनाः, वृथा न। समासबलात् किं जातं? प्रतिपाद्यः अर्थः न प्रतिपादितः, अन्यथा अर्थः प्रतिपादितो जातः। विधेया विमर्श दोषः इति दोष प्रकरणे गण्यते। बहुत्र वाक्ये अस्माभिः एतत् क्रियते। प्रतिपाद्यतया यः मुख्यः अर्थः सः न प्रतिपाद्यते, किञ्चित् भिन्नः अर्थः प्रतिपादितो भवति। विधेय अविमर्शः अर्थः अयम्। अयं दोषः। तर्हि अयं दोषः श्लोके अस्ति। अयं दोषः श्लोके स्थितः। तर्हि एतत् काव्यं वा न वा इति प्रश्नः भवति। कश्चित् काव्यलक्षणं यदुक्तवान् तत्र अदोषौ शब्दार्थौ इति, इदानीं सदोषौ शब्दार्थौ, तथा उत्पन्नं खलु। सदोषौ शब्दार्थौ इति जानाति। तस्मात् दर्पणकार एतच्चिन्त्यमस्ति लक्षणं। तो हि प्रायः 200 वर्षतः आरभ्य एतत् उत्तमं लक्षणम् इति स्वीकृतवन्तः सर्वे। दर्पणकारः न तथा इच्छति, एतच्चिन्त्यमस्ति, तथा न उच्यते। पूर्वद्वेषात् किमपि अयं खण्डयति, अन्यथा खण्डनं वस्तुतः न सम्भवति। एवं सामान्यः तथा तेषां ज्ञानं न भवति। वार्तायां तथा प्रसारः भवति। पूर्वद्वेषः अस्ति इति शङ्का। कश्चिदाह 200 वर्षेभ्यः, यतोहि एषः ग्रन्थ एतल्लक्षणमुक्तवान् ग्रन्थकारः 12 शतके आसीत्, दर्पणकारः 14 शतके। प्रायः 200 इयर् ग्याप् अस्ति। तावत्पर्यन्तं महाजन इति प्रसिद्धो जातः। लक्षणं नाम अस्य एतेन उक्तं लक्षणमेव काव्यलक्षणम् इति आसीत्। पुनः तादृशस्य प्रतिष्ठितस्य जनस्य खण्डनं क्रियते चेत् सः सम्यक् न जानाति भो। प्रायः न जानाति, अध्ययनं सम्यक् न कृतवान् इति वा कथयन्ति। तस्मात् अस्माभिः ग्रन्थकर्तुः नाम न उच्यते। कश्चिदाह सभायां पुरुषसरस्वती इति प्रसिद्धः। सरस्वती पुरुषरूपेण आगता, पुरुषसरस्वती तथायं प्रसिद्धः। तादृशः एवं दुष्टं लक्षणं वर्तते। एतत् काव्यं न इति उच्यते वा, अथवा काव्यमेव इति उच्यते वा? पश्यतु, तर्हि काव्यं न इति उच्यते वा? न भवति। प्रत्युत ध्वनित्वेन उत्तमकाव्यता अस्य अङ्गीकृता। एष एव ग्रन्थकारः किं कृतवान् स्वग्रन्थे?
एतत् काव्यं ध्वनियुक्तं काव्यमिति कारणात् उत्तमकाव्यकोटौ अन्तर्भवति इत्युक्तः परिच्छेदान्तरे अग्रे अग्रे ग्रन्थे ध्वनिः काव्ये अस्ति इति कारणात् उत्तमकाव्यवर्गे गणना कृता किन्तु एतस्य काव्ये एतेन उक्तं काव्यलक्षणं यदस्ति तत् काव्यलक्षणं स्वीकृत्य परिशीलयामश्चेत् इदं काव्यं न भवति तथैव यत्र यत्र प्रधानतया व्यङ्ग्यः अर्थः भवति तत् ध्वनिकाव्यं तेन लक्षणकृता कः सः ग्रन्थकारः कः परं पश्यामः इदानीम् उच्यते चेत् विश्वासः न भवति सभात्यागं कुर्युः केचन पक्षपातबुद्धयः भवन्ति सभात्यागमपि कुर्वन्ति यतोहि सम्प्रति मया किमपि कर्तुं न शक्य इत्यादयः बहवः अर्थाः अहं पूर्णतया सम्प्रति पराजितः अस्मि इत्यादयः नानाध्वनयः अत्र प्रतीयन्ते रावणः अत्यन्तं चिन्तामग्नः प्रायः मृतप्रायः अस्ति रावणस्य अत्यन्तं किं पराभवः दृश्यते रावणस्य पराभवः एव वर्णनीयः अस्ति वस्तुतः सः एवं मार्गेण वर्णितः तस्मात् ध्वनिकाव्यत्वेन इदम् उत्तमं काव्यं दोषवत्वेन काव्यमेव न इदानीं कः पक्षः आश्रियते इति प्रश्नः भवति सदोषौ न भवेत् अदोषौ तस्मात् औव्याप्तिर्लक्षणदोषः न्यायशास्त्रे भवद्भिः अग्रे ज्ञास्यते अतिव्याप्तिः औव्याप्तिः असंभवः इति लक्षणस्य दोषत्रयं विद्यते अलक्ष्ये लक्षणगमनम् अतिव्याप्ति लक्ष्ये लक्षण अगमनम् औव्याप्ति पुनः लक्षणस्य आत्यन्तिक अनन्वयः कुत्रापि लक्षण अन्वय एव न भवति असंभवः कुत्रापि लक्षणान्वयः न भवति मानवस्य किं लक्षणम् इति चेत् शिलारूप बुद्धिमान् मानवः कुत्र अन्वयः लक्षणमेव कुत्रापि न अन्वयति असंभवदोषः अतिव्याप्तिः नाम यद् अस्माकम् इष्टं नास्ति तत्रापि लक्षणसमन्वयः भवति का नाम गौः इति पृष्टे सति शृङ्गवती गौः इति कोऽपि लक्षणमुक्तः शृङ्गवती गौः लक्षणं नाम किं स्यात् लक्ष्यस्थानं गोपदार्थः यः अस्ति तत्र एव अन्वितः स्यात् लक्षणं नाम तथा शृङ्गवती गौः इति उच्यते चेत् शृङ्गवत्वं गोत्वम् इति उच्यते चेत् मृगादिषु अपि लक्षणसमन्वयः सम्भवति खलु शृङ्गवत्वं तत्राप्यस्ति अलक्ष्ये गोभिन्नस्थाने अपि गोलक्षणं समन्वयति लक्षणस्य अतिव्याप्तिः इति उच्यते अलक्ष्ये लक्षणगमनम् अतिव्याप्तिः औव्याप्तिर्नाम लक्षैकदेशे लक्षणसमन्वयः न भवति अव्याप्तिः
लक्ष्यस्थानं न व्याप्नोति लक्षणं लक्षणवाक्यम् अव्याप्ति अव्यापनम् एवं भवति। क्षीरदातृत्वं गोत्वम् इति कोऽपि कथयति। इदानीं सर्वेषु गोपिण्डेषु एतल्लक्षणं नास्ति। सर्वाः गावः क्षीरं न यच्छन्ति। गावः एव, किन्तु एतत् लक्षणं गोषु न सम्भवति, न अन्वयति। तस्मात् अव्याप्ति एवं दोषाः भवद्भिः न्यायशास्त्रे द्रष्टुं शक्याः सन्ति। अत्रापि तथैव अव्याप्तिः अत्र लक्षणदोषः, लक्षणस्य दोषः अत्र दृश्यते। कः अयं दोषः? अव्याप्तिनामकः दोषः। यतोहि एतत् काव्यमिति स्वीक्रियते अस्माभिः। सहृदयाः एतत् पद्यं श्रुत्वा एतत् सुन्दरं काव्यमिति कथयन्ति, किन्तु त्वया उक्तं लक्षणम् अत्र न समन्वयति, न व्याप्नोति, एतत् स्थानं न व्याप्नोति तव लक्षणं। तस्मात् अव्याप्तिः लक्षणदोषः। अतिव्याप्त्यव्याप्त्यसम्भवरूपदोषत्रयवर्जितं लक्षणम् इति लक्षणस्य लक्षणम्। अतिव्याप्ति अव्याप्ति असम्भवरूपदोषत्रितयवर्जितं लक्षणं। यत्किञ्चित् लक्षणं भवति, लक्षणं नाम तदेव। अव्याप्ति उत्पद्यते खलु। काव्यमिति निर्णीते स्थाने काव्यलक्षणं न व्याप्नोति, न अन्वयति। अव्याप्ति अव्याप्तिर्लक्षणदोषः। तदा तस्य ग्रन्थकर्तुः अनुयायिनः केचन उक्तवन्तः, हे काव्यं तत् ननु कश्चित् अंशः अत्र दृष्टः, न पुनः सर्वः एव अंशः। श्लोकाः यः अस्ति यत्र चत्वारः चरणाः सन्ति, अत्र अंशे दोषः, सर्वः भागः न दृष्टः। ननु कश्चित् अंशः एव अत्र दुष्टः, न पुनः सर्व एव इति चेत् दर्पणकारः उक्तवान्, भवद्भिः तथा उच्यते वा? भवतां पारगमनं नास्ति, न भवति। ईदृश दुर्बलयुक्तिं प्रदर्शयन्तः भवन्तः मम पुरस्तात् न जीवन्ति। यत्र अंशे दोषः सः अकाव्यत्वप्रयोजकः, यत्र ध्वनिः सः उत्तमकाव्यत्वप्रयोजकः इत्यंशाभ्याम् उभयतः आकृष्यमाणमिदं काव्यम् अकाव्यं वा किमपि न स्यात्। एवमुच्यते चेत् भवद्भिः यत्र अंशे दोषः, अयम् अंशः अकाव्यम्। एते दोषरहिता भागः यः अस्ति अयं काव्यम्। इदानीम् अभिज्ञस्य कस्यचित् प्रश्नः भवति, समग्रमिदं पद्यं काव्यं वा न? लक्षणकर्तुः अनुयायिनः उक्तवन्तः, किमुक्तः? विषयदोषः अस्ति। तर्हि यत्र दोषयुक्तौ शब्दार्थौ अस्मिन् भागे सः भागः न काव्यम्, अकाव्यम्। दोषरहितः यः भागः अस्ति सः भागः काव्यम्। तर्हि सम्प्रति प्रश्नः, समग्रमिदं पद्यं काव्यं वा न? उभयतः आकृष्यमाणम्, उभयतः अस्मिन् पक्षे च आकृष्यमाणमिदम्।
रज्जुक्रीडा भवति खलु, स्पोर्ट्स् मध्ये वा कदाचित् उत्सवकाले वा भवति एवं स्वीकृत्य उभयतः एवम् आकर्षणं भवति, पक्षद्वयम् एवम् एवं भवति। तद्वत् उभयतः पक्षद्वये अपि आकृष्यमाणमिदम् एतत् पक्षीयाः कथयन्ति एतत् काव्यमेव स्यात्, काव्यमेव काव्यमेव इति वदन्ति। एतत् पक्षीयाः किं कुरु, काव्यं न इति वदन्ति। काव्यम् अकाव्यं किमपि न स्यात्। यत्र निर्णयः कर्तुं न शक्यः तत् पेण्डिङ्ग् भवति खलु। काव्यमित्यपि न वक्तव्यं, काव्यं न इत्यपि न वक्तव्यं, पेण्डिङ्ग् केस् तथा भवति। काव्यम् अकाव्यं किमपि न स्यात्। तदेव कथयति, यत्र अंशे दोषः सः अकाव्यत्वप्रयोजकः। यत्र अंशे दोषः अस्ति अयं भागः अस्य श्लोकस्य अकाव्यत्वकारकः अस्ति। प्रयोजकः नाम कारकः इति भावः। अयं भागः अस्य पद्यस्य अकाव्यत्वकारकः दोषवत्वात्। पुनः अयं भागः उपरितनभागः ध्वनियुक्तः अस्ति, दोषशून्यः अस्ति इति कारणात् उत्तमकाव्यत्वप्रयोजकः, उत्तमकाव्यत्वकारकः अस्ति। इदानीम् आभ्यां द्वाभ्याम् अंशाभ्याम् उभयतः आकृष्यमाणमिदं पद्यं काव्यं वा अकाव्यं वा किमपि न स्यात्। आक्षेपः सम्यक् कृतः खलु। अयं ग्रन्थकारः कः इति सम्प्रति केचन जिज्ञासमानाः आसन्। अयं ग्रन्थकारः कः स्यात् इति। दोषः उक्तः इति तु स्पष्टम् इति सर्वे उक्तवन्तः। तस्मात् मध्ये कोऽपि उक्तवान्, मन्दं मन्दम् उक्तवान् सः, अयं ग्रन्थकारः काव्यप्रकाशकः, बहिः उच्चैः न वक्तव्यं, काव्यप्रकाशकः। तो हि भट्टोजी दीक्षितः सिद्धान्तकौमुदी ग्रन्थे अस्य सूत्रस्य अर्थम् अन्यथा व्याख्यातवान्। स्वीकर्तुं न शक्यं झटिति। भाष्यकारः महाभाष्यकारः अत्र दुष्टप्रयोगं कृतवान्, झटिति स्वीकर्तुं न शक्यं। तद्वत् भवति। दोषः यदा पूर्णतया प्रदर्श्यते दोषस्तु कृतः, दोषः कृतः इति यदा जनाः स्वीकुर्वन्ति तदा नाम उच्यते अयं ग्रन्थकारः, इदानीं स्वीकारः भवति। पूर्वमेव उच्यते चेत् सम्यक् त्वया न दृष्टं, पठतु, किञ्चित् पठतु इति वदन्ति। सम्यक् दृष्ट्वा एव उक्तमस्ति दर्पणकारेण। न च कञ्चिदेव अंशं काव्यस्य दूषयन्तः श्रुतिदुष्टादयो दोषाः किं तर्हि सर्वमेव काव्यम्। श्रुतिदुष्टादयः दोषाः सन्ति, दोषप्रकरणे उच्यते। श्रुतिदुष्टदोषः नाम
अस्माभिः पूर्ववर्षे दृष्टमासीत् शृङ्गाररसवर्णने वा रसवर्णने वा तीक्ष्णशब्दप्रयोगः क्रियते चेत् दोषः भवति। मृदुः कोमलः अर्थः यत्र भवति तत्र तीक्ष्णशब्दः न प्रयोक्तव्यः, दोषः भवति। श्रुतिदुष्टदोषः, श्रुतिर्नाम श्रवणं, श्रवणेन्द्रियं, तत्र किञ्चित् क्लेशं जनयति। यथा माघः कृतवान् कोमलतया विन्यसनीयः अर्थः श्रियः पति श्रीमति शासितुं जगन्निवासो वसुदेव सद्मनि वसन्ददर्शावतरन्तमम्बराधिरण्यगर्भाङ्गभुवं मुनिं हरिः। कोमलपदविन्यास एव अस्ति। श्रीकृष्णः नारदं दृष्टवान् इति वक्तव्यं। नारदश्रीकृष्णयोः महान् सम्बन्धः, कल्पकल्पान्तरसम्बन्धः अस्ति। कश्चन स्वामी, अन्यः भक्तः, तयोः यः सम्बन्धः अस्ति सः सम्बन्धः निरुपमः, लोके वर्णयितुं न शक्यः। स्वामिभक्तयोः सम्बन्धः। नारायणस्य अत्यन्तं प्रियतमः नारदः, सः कृष्णस्य गृहं प्रति आगच्छन् अस्ति। आकाशमण्डले नारदः कृष्णेन दृष्टः। ददर्श श्रियः पति श्रीमति शासितुं जगन्निवासो वसुदेव सद्मनि वसन् ददर्शावतरन्तमम्बरात्, अम्बरादवतत्तरन्तं ददर्श। हिरण्यगर्भाङ्गभुवं नारदः इति वक्तव्ये। हिरण्यगर्भाङ्गभुवं मुनिं। हिरण्यगर्भः नाम ब्रह्म, तस्य अङ्गं नाम देहः, तस्मात् जातः। वसन्ददर्शावतरन्तमम्बराधिरण्यगर्भाङ्गभुवं मुनिं हरिः। श्रुतिदुष्टः अयं दोषः। ईदृशाः बहवः दोषाः सन्ति। सप्तमपरिच्छेदे उच्यते दर्पणग्रन्थे। सः परिच्छेदः अस्माकं पाठ्यत्वेन नास्ति। तादृशाः दोषाः काव्यं दूषयन्ति। काव्यं दूषयन्ति। श्रुतिदुष्टादयो दोषाः रसदूषकाः भवन्ति। रसः दुष्टश्चेत् पूर्णं काव्यं दुष्टम् इत्यर्थः। यथा देहे आत्मा दुष्टश्चेत् सर्वं नष्टप्रायः। बुद्धिः एव दुष्टा चेत् किं कर्तुं शक्यते? उन्मत्ता, मैड सञ्जाता चेत् सर्वं गतम्। काव्ये आत्मस्थानीयः खलु रसः। रसः आत्मा, शब्दार्थौ शरीरं। रसः आत्मा इत्युच्यते। श्रुतिदुष्टादयो दोषाः सन्ति। ते दोषाः कञ्चन अंशं, कञ्चन भागं, काव्ये कञ्चन भागं न दूषयन्ति। किं तर्हि? सर्वमेव काव्यम्। यतो हि श्रुतिदुष्टादयो दोषाः रसदूषकाः। तीक्ष्णवर्णप्रयोगः कदाचित् कदाचित् गुणाय भवति। वीरादिरजसः यदा भवति तदा गुणः भवति, तदा कोमलवर्णविन्यासः न भवेत्।
ओजोगुणः इति भवद्भिः दृष्टमासीत् पूर्वम्। ओजोगुणयुक्तः अर्थः रसः प्रतिपाद्यः चेत् तीक्ष्णशब्दविन्यासः श्रुति कटुवर्णः प्रयोक्तव्यः। श्रवणे किञ्चित् कठोरः वर्णः प्रयोक्तव्यः, तेन तत्र अर्थस्य परिपुष्टिः सम्यक् सङ्गतः। अत्र किञ्चित् वक्तव्यमस्ति, न च कञ्चिदेव अंशं काव्यस्य दूषयन्तः श्रुतिदुष्टादयो दोषाः, किं तर्हि सर्वमेव काव्यं दूषयन्तः दोषाः। समग्रं काव्यं दूषयन्ति इति कारणादेव ते दोषाः इत्युच्यन्ते। समग्रं काव्यं दूषयन्ति। अग्रिमभागस्य विवरणं किञ्चित् बहु अस्ति, महाराजः माम् आह्वयति इदानीम्। अग्रिमवर्गे पश्यामः। एतत् स्टाप् जातं खलु।